नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं भारतीय वैज्ञानिकाः इत्यस्य विषयस्य चतुर्दश भागस्य विषये आलोचनां करिष्यामः। चतुर्दश भागस्य विषयस्य नाम भवति वैज्ञानिकाः भावमिश्राः। तर्हि आगच्छन्तु विषयारम्भं कुर्मः। प्राचीन भारतीय औषधीय शास्त्रस्याचार्यः भावमिश्रः अभूत्। अयम् औषधीय शास्त्रस्यन्तिमाचार्यः आसीत्। अयं भावमिश्रः 1550 तमे वाराणसीम् उवाच। तस्य पितुः नाम तटकमिश्रः अभूत्। स तत्समये प्रकाण्डविद्वान् आसीत्। स प्रायशः 400 छात्रान् आयुर्वेद चिकित्सा शास्त्रयोः शिक्षाम् अददात्। भावमिश्रः स्वस्मिन् प्रसिद्धे पुस्तके भावप्रकाशे प्राचीन विदुषां प्रसिद्धकृतीनां विषये च उल्लेखयामास। चिकित्सा संबंधीय स्वीय अनुभव विषये वर्णितवान्। चिकित्सा शास्त्रस्य क्रमबद्धेतिहासः तस्य प्रमुख विभागानां वर्णनं विस्तृतरूपेण स च अकरोत्। तत्पुस्तके चिकित्सा शास्त्र संबंधीय विभिन्न विषयेषु क्रमबद्धता विद्यते। यया प्राचीन आयुर्वेद विषयाः स्पष्टीयन्ते। भावमिश्रः प्रप्रथम भारतीयः भवति यः विदेशी औषधीनां प्रयोगम् अकरोत्। भावमिश्रस्य काले अनेके विदेशिनः समागच्छन्तः आसन्। तेषु विदेशेषु पुर्तगालः अन्यतमः भवति। ते पुर्तगालाः व्यापारार्थं भारतम् आजग्मुः। भावमिश्रस्य पुस्तकं भावप्रकाशः अद्यापि आयुर्वेदस्येकः महत्वपूर्णग्रन्थः भवति। अयं च ग्रन्थः सम्माननीय पाठ्यपुस्तकरूपेण सर्वैः च आद्रियते इति। अद्य एतावत् पर्यन्तं चतुर्दश भागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः पंचदश भागस्य विषये आलोचनां विधास्यामः। अस्मात् सर्वेभ्यः धन्यवादाः। नमो नमः।